Gurupyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will chant Yantrodharaka Hanuman Stotram. Yantrodharaka Hanuman Stotra has immense importance as it is well known for its wish-fulfilling nature. Reciting this stotra is a great way to pray to Lord Hanuman for his mercy. Also, it is a great stotram to bestow good health, fame, protection, knowledge and wealth. नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनरुत्तमहाबाहुं सर्वशत्रुनिवारणम् नानारत्नसमायुक्तकुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैतुडमाहवे वासिनं चक्रतीतस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीदयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् सर्वदा मास्तु सन्देहो हरिसाक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम् इति श्रीव्यासतीर्थविरचितं हनुमत्स्तोत्रं सम्पूर्णम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव हनुमान् नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व हनुमान् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष हनुमान्. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare
Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.